आचार्याः बनमाले विश्वालवर्याः अस्य शैक्षिकवृत्तस्य अस्माकं केंद्रीय संस्कृत विश्वविद्यालयस्य शैक्षिकवृत्तस्य अधिष्ठातारः सन्ति तैः सह अहं बहु पूर्वमपि कार्यं कृतवान् लेखनानुवाद प्रशिक्षण कार्यशालायां ते आगताः आसन् तदानीमपि कार्यं कृतवान् तेषामेव रेकमेंडेशन अस्ति अहं संयोजकरूपेण नियुक्तः इत्युक्ते तेषां कृते फॉरवर्ड कृतम् तत् तैः उक्तम् अनयोः नाम लिखन्तु इति अतः ते अत्यन्तं वत्सलाः सन्ति कनिष्ठानां विषये तेषां तथा प्रीतिः अस्ति अस्माकं आह्वानम् अंगीकृत्य उद्बोधकरूपेण अद्य अस्मान् अनुग्रहीष्यन्ति अतः अहं जनसंपर्काधिकारिणम् अजय कुमार मिश्रवर्यं निवेदयामि शैक्षिकवृत्तस्य अधिष्ठातॄन् पादप प्रदानेन सत्कुर्वन्तु इति इदानीम् अस्माकं शुश्रूषा अस्ति आचार्याणां सर्वेषाम् उद्बोधनानि श्रोतुं वस्तुतः यदुक्तं पण्डितमहोदयैः नहि कस्तूरिका मोदः शपथेन विभाव्यते इयम् अस्माकं परम्परा एव अस्ति पण्डितराजस्य वचनम् अहं तदानीं स्मरामि स्म इदानीम् एते वदन्तः आसन् किं सेव्यते सुमनसा मनसापि गन्धः किं सेव्यते सुमनसां मनसापि गन्धः कस्तूरिका जननशक्तिभृता मृगेण वयं स्वयमेव यदि तादृशं सौरभम् उत्पादयितुं समर्थाः तर्हि किमर्थम् इतस्ततः अस्माभिः अटनीयम् एवम् एतादृशाः आचार्याः एतादृशी महती वरेण्या आचार्यपरम्परा अस्माकं संस्कृतक्षेत्रे विद्यते इति अस्माकं सर्वेषां सौभाग्यमेव अहं सप्रणति आचार्य बनमाली विश्वाल महोदयान् प्रार्थये कृपया ते आगत्य अस्मान् उद्बोधयन्तु वर्णानाम् अर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारौ वन्दे वाणिविनायको ध्वनि श्रूयते वा सर्वेभ्यो नमांसि यथा भवन्तः सर्वे जानन्ति छात्राः अपि क्वचित् जानीयुः इदानीं च प्रस्तावक महोदयेन डॉक्टर गणेश पंडित महोदयेन उक्तम यत् माननीय कुलपति महोदयेन आचार्य श्रीनिवास बर्खेडी महोदयेन अयम प्रवर्तमानः वर्षः शैक्षिक गुणोत्कर्ष वर्ष रूपेण उद्घोषितः अतः अस्मिन् वर्षे अस्याः सप्तदिनात्मिकायाः कार्यशालायाः आयोजनम् अत्यन्तं प्रासंगिकं लाभकरं च वर्तते कार्यशालायाः विषयः महत्वपूर्णः वर्तते एक्सलेंस इन एजुकेशन क्वालिटी एक्सप्लोरिंग न्यू इंप्रेशन इन शास्त्रिक लर्निंग एंड रिसर्च अर्थात स्वाध्यायः शिक्षा शोधः शास्त्र शिक्षा प्रसंगे शास्त्र शोध प्रसंगे च वर्तते एतस्याः कार्यशालायाः एतद् भवति उद्घाटन सत्रं वास्तविकं व्याख्यानं तु आमन्त्रितैः विद्वद्भिः व्याख्यातृभिः यथा प्रसंगं करिष्यते एव अस्माभिस्तु केवलं आदौ किञ्चित् प्रास्ताविकरूपेण प्रस्तोतव्यम् शैक्षिक गुणोत्कर्षः नाम काचित् तादृशी प्रक्रिया वर्तते यस्याः मुख्यम् उद्देश्यं भवति शिक्षायाः गुणवत्तायां वृद्धिः अत्र शिक्षायाः विभिन्नपक्षेषु सुधारात्मकसंशोधनम् आवश्यकं तदर्थं प्रयासः क्रियते पाठ्यक्रमेषु पाठ्यक्रमेषु संशोधनं
तथा शिक्षक छात्र संबंधे तथा अन्यत्र च किंचित् संशोधनम् आवश्यकम् गुणवत्ता आनेतुम् एवमेव शैक्षिक सूचना प्रौद्योगिक्याः सम्यक् उपयोगः अपि आवश्यकः। अनया गुणवत्तया छात्राणाम् उत्कृष्टं शिक्षाप्रदानं शिक्षाग्रहणं च संभवति। अस्याः कार्यशालायाः विषयः अत्र विषये शीर्षके वा पदत्रयं महत्वपूर्णं वर्तते, यस्यां परस्परं सम्बन्धोऽपि वर्तते। स्वाध्यायः, शिक्षा, शोधश्च। स्वाध्यायशब्दस्य तात्पर्यं मुख्यतया द्विविधं भवितुम् अर्हति। स्वं नाम आत्मा, यतो हि प्रतिजीवम् आत्मा वर्तते भिद्यते अपि। स्वस्य अध्ययनं नाम आत्मनः अध्ययनम्, अर्थात् आत्माध्ययनम्। ऐसा कश्चन प्राचीनः भारतीयः आध्यात्मिकः धार्मिकः तथा दार्शनिकश्च अभ्यासः, यत्र मानवः आत्मनः तथा ब्रह्मणः अध्ययनं करोति, अर्थात् स्वाध्यायेन तस्य ब्रह्मज्ञानं भवति। स्वाध्यायः अध्येतव्यः इति तैत्तिरीय आरण्यकवचनं तथा स्वाध्यायान् मा प्रमदः इति तैत्तिरीय उपनिषद्वचनम् अपि अस्मिन्नपि अस्मिन्नेव अर्थे गतार्थं भवति। अर्थात् आत्माध्ययनं कर्तव्यम्। एतेन आत्मविकासाय जागरूको भवितुं प्रेरणा लभ्यते। स्वाध्यायस्य भिन्नोऽपि अर्थः भवितुम् अर्हति। वेदाध्ययनम्, आत्मचिन्तनम्, आत्ममननमपि स्वाध्यायपदेन अवगम्यते। शिक्षा नाम काचित् महत्त्वपूर्णा निरन्तरप्रक्रिया, यत्र ज्ञानकौशलमौलिकमूल्यानि प्राप्तुं व्यक्तिः सज्जः भवति, प्रस्तुतो भवति। ऐसा काचन सामाजिकी प्रक्रिया अपि वर्तते, यया जीवनस्य विविधपक्षान् शिक्षितुम् अध्येतुं वा साधनानि प्रदीयन्ते। शोधो नाम नूतनज्ञानरचनायै तथा तत्सम्बद्धसमस्यानां समाधानार्थम् एका वैज्ञानिकी आदर्शभूता च सततप्रक्रिया वर्तते। एवं स्वाध्यायः, शिक्षा तथा शोधः एतत्त्रयं समुदितमेव महत्त्वपूर्णं भवति। एताश्च प्रक्रियाः ज्ञानस्य विकासप्रसङ्गे सर्जनात्मकविकासदिशायां च सम्भूय कार्यं कुर्वन्ति। इदानीं स्वाध्यायस्य भिन्नोऽपि अर्थः यः वर्तते सः विचारणीयः अर्थः, यस्मिन् अर्थे इयं कार्यशाला आयोजिता वर्तते। स्वाध्यायो नाम सेल्फ स्टडी, यथा पण्डितमहोदयैः अत्र उल्लिखितं, स्वतन्त्रतया अध्ययनम्। अर्थात् यत्र नियमितस्य अध्यापकस्य नियमितायाः कक्षायाः वा आवश्यकता न भवति, किन्तु तादृशी स्वाध्यायसामग्री अपेक्षते, यथा अस्माकं विश्वविद्यालयस्य दीक्षापुस्तकानि वर्तन्ते, तत्र प्रथमदीक्षा, द्वितीयदीक्षा, तृतीयदीक्षा, चतुर्थदीक्षासु यानि पुस्तकानि रचितानि वर्तन्ते, तानि च सर्वाणि पुस्तकानि स्वाध्यायसामग्रीरूपेण प्रस्तुतानि सन्ति। शिक्षा नाम सामाजिकसंस्कृतौ ज्ञाननैतिकताकौशलानां सहभागितायाः कश्चन माध्यमः, येन समाजे समृद्धिः सम्भवेत्। यथा शोधार्थम् अस्माकं विश्वविद्यालये कश्चन स्वतन्त्रः परिसरः, गङ्गानाथपरिसरः समर्पितः वर्तते। मन्मते तथैव शास्त्ररक्षणाय, शास्त्रशिक्षणाय च अस्माकं विश्वविद्यालये
कश्चन परिसरः तदर्थं समर्पितः भवेत् यत्र भिन्नया शरण्या शास्त्ररक्षणाय शास्त्रशिक्षणाय च व्यवस्था भवेत्। अन्यत्र तु यत् सामान्यम् अध्ययनम् अस्माभिः विभिन्न कार्यग्रहणं क्रियते तथैव भविष्यति, परन्तु एकस्मिन् परिसरे यथा यदि एवं भवति तत्र पक्षे शास्त्रस्य शिक्षणे आधुनिकोपकरणानाम् उपयोगः भवेत्। पक्षान्तरे च अस्माकं गुरुकुलपरम्परायां यथा शास्त्ररक्षणव्यवस्था शास्त्रशिक्षणव्यवस्था कल्पिता आसीत् तथैव कल्पयितुं शक्यते एकस्मिन् परिसरे कुत्रचित्, यत्र एकस्य ग्रन्थस्य रक्षणाय अथवा एकस्य विषयस्य शिक्षणाय तत्र व्यवस्था भवति। तत्र सर्वाणि पत्राणि जानि अस्माकं छात्रैः पठ्यन्ते, तानि सर्वाणि पत्राणि ते न पठेयुः, तथा एकस्मिन् एकं ग्रन्थं ते आजीवनं मतलब आशिक्षान्तं जानि वर्षाणि ते अध्येतुं अत्र आगतः तेषु सर्वेषु वर्षेषु ते एकमेव ग्रन्थम् एकस्मात् गुरोः भवतु बहुभ्यः गुरुभ्यो वा भवतु, किन्तु ग्रन्थः एकः एकं वा ग्रन्थं सः पठिष्यति। तत् पठित्वा सः अन्ते एवं प्रमाणपत्रं लब्धुम् अर्हति यथा अष्टाध्यायी पण्डितः अथवा रसगङ्गाधरपण्डितः, एवं किञ्चित् प्रमाणपत्रमपि तस्मै दातुं शक्यते। एवं शास्त्र रक्षणविषये शास्त्र शिक्षण प्रसंगे गुणोत्कर्षः कथं भवितुम् अर्हन्ति इति अस्मिन् विषये डाक्टर् गणेश पण्डित महोदयेन इदानीम् एकं पुस्तकं सज्जीक्रियते इति सूचना अस्माभिः लब्धा। तत् पुस्तकम् अचिरादेव प्रकाशितं भविष्यति, मन्ये अस्याः कार्यशालायाः अन्ते तस्य लोकार्पणमपि कदाचित् सम्भवेत्। तत्र पुस्तके योगदानार्थं विद्वद्भ्यः तैः पण्डितमहोदयैः केचन अंशाः ध्येयांशाः तत्र निर्दिष्टाः वर्तन्ते, ते अंशाः मया दृष्टाः। ते वस्तुतः गुणोत्कर्षप्रसङ्गे अत्यन्तं प्रासङ्गिकाः सन्ति, ते एव अंशाः मया अत्र किञ्चित् उल्लिखितम् अत्र वक्तुम् उत्साहे। पारम्परिकशास्त्रप्रणयनपरम्परायाः संरक्षणम् एकं तत्र वर्तते, प्रिजर्वेशन् आफ् ट्रेडिशनल् टेक्स्ट् स्कलर्लि रिगोर् शास्त्रैषणा मेण्टर्शिप् अण्ड् गुरुशिष्यपरम्परा, तत्र एकः अंशः वर्तते गुरुशिष्यपरम्परायाः परिवर्धनं, होलिस्टिक् डेवलप्मेण्ट् समग्रविकासः, इण्टर् डिसिप्लिनरि लर्निङ्ग् अन्तःशास्त्रीयं बहुविषयकम् अध्ययनं संशोधनं च, आप्लिकेशन् आफ् नालेज् ज्ञानानुप्रयोगः, तत्र भाषादक्षता अपि वर्तते, कल्चरल् प्रिजर्वेशन् संस्कृते संरक्षणम्, अडप्टेशन् आफ् मोडर्न् वर्ल्ड् आधुनिक शास्त्रेण आधुनिक विद्यया आधुनिकजगता सह प्राचीनज्ञानविज्ञानयोः योजनं यथा भवेत् संयोजनं यथा भवेत्, एवं ग्लोबल् अवेर्नेस् वैश्विकी जागर्या इत्यादयः नैके विषयाः तत्र निर्दिष्टाः सन्ति। तेषु विषयेषु मन्ये विद्वांसः इदानीं लेखान् लिखन्ति, तेषां लेखानाम् अत्र प्रकाशनं भवति चेत् अस्माकं विश्वविद्यालयस्य शैक्षिक गुणोत्कर्षप्रसङ्गे एकं मानकं किं कहे हेण्ड्बुक् भवितुम् अर्हति। एतत् बहु न वक्तव्यम्, अस्माकं कुलपतयः सन्ति अत्र मार्गदर्शनं कर्तुं, तान् वयं शृणुमः। अन्ये च विद्वांसः अत्र सन्ति, तेषामपि विचारान् शृणुमः। अतः एतदेव उक्त्वा विरमामि, धन्यवादः। धन्यवादाः। स्वाध्यायात् योगमासीत, योगात् स्वाध्यायमामनेत्, स्वाध्याययोगसम्पत्त्या परमात्मा प्रकाशते। भवद्भिः सम्यक् अस्माकं कृते मार्गदर्शनं प्रदत्तं, वयं धन्याः स्मः। आचार्य बन्माली विश्वाल् महोदयेभ्यः अपि